भूधातोः कर्तरि लृट्लकारे परस्मैपदे रूपाणि भूधातोः कर्तरि लृट्लकारे परस्मैपदे रूपाणि भविष्यति भविष्यति भविष्यतः भविष्यतः भविष्यन्ति भविष्यन्ति भविष्यसि भविष्यसि भविष्यथः भविष्यथः भविष्यथ भविष्यथ भविष्यामि भविष्यामि भविष्यावः भविष्यावः भविष्यामः भविष्यामः भविष्यति भविष्यतः भविष्यन्ति भविष्यति भविष्यतः भविष्यन्ति भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यसि भविष्यथः भविष्यथ भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः भविष्यामि भविष्यावः भविष्यामः भविष्यामि भविष्यावः भविष्यामः भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः भविष्यामि भविष्यावः भविष्यामः भविष्यामि भविष्यावः भविष्यामः भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः